ग्रथितं भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराण मुनिना मध्ये महाभारते अद्वैतामृतावासिनीं भगवतीं अष्टदशाध्यायिनीं अम्बतां सन्दधामि भगवद्गीतेर्भवदेशिनीं नमोस्तुते व्यास विशालबुद्धे दुलारविन्दाय तपत्रनेत्रा येन त्वया भारततैलपूर्णः प्रज्वालितज्ञानमया प्रदीपः प्रपन्ना परिचारयतो प्रदत्तैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः सर्वोपनिषदो गावो दुक्ता गोपालनन्दना वातो वत्स सुधीर्भोक्ता दुक्तं गीतामृतं महः वसुदेवसुतं देवं कंसचान्दुलमातरं देवकी परमानन्दं कृष्णमन्दे जगद्गुरु भीष्म अर्जुन विषादयोग धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेता युयुत्सवः ममाका पाण्डवश्चैव किम् अकुर्वत् संजय संजय उवाच दृष्ट्वा तु पाण्डवानीकं युद्धं दुर्योधनस्तदा आचार्यमुपसंगम्य राजा वचानमब्रवीत् पश्यैतं पाण्डुपुत्राणाम् आचार्य महतीं च मुं द्युधं द्रुपदपुत्रेण तव शिष्येण धीमता आदाशूरा महेश्वश भीमर्जुन समायुधि युयुधानो विरातश्च द्रुपतश्च महारथः दृष्टा केतुश्च कीर्तना काशीराजश्च वीर्यवान् पुरुचिकुन्तिभोजश्च शैव्यश्च नरपुङ्गवः युधामान्युश्च विक्रान्ता उत्तमौजाश्च वीर्यवान् सौभद्र द्रौपदेयाश्च सर्व एव महारथः अस्माकं तु विशिष्ट एतानि भोधा द्विजोत्तम नायका मम सैन्यस्य संज्ञप्तं तां ब्रवीमि ते भावं भीष्मश्च कर्णश्च कृपश्च समतिं जयः अश्वत्थामाभिकर्णश्च सौमदतिस्ततैव च आने च भावशूरा मदते त्यक्त्वा जीविता नानाशस्त्रप्रहाराणा सर्वे युद्धविशारदा अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्विनमेतेषं बलं भीमाभिरक्षितं अयानेषु च सर्वेषु याता भागामवस्थिता भीष्ममेवाभिरक्षन्तु भवन्तः सर्व एव हि तस्य सञ्जनयं नाशं गुरुवृद्धा पितामह श्रीमानादं विनद्योचै शङ्कं धर्मो प्रतापवान् तथा शङ्कश्च वीर्यश्च पानावानकगोमुखः सहस्यैवाभ्ययम्यन्ता सशब्दस्तु मूलोऽभवात् तथा श्वेतैरयैर्युक्ते महति स्यन्दने स्थितौ माधव पाण्डवश्चैव दिव्यौ शङ्ख्यो प्रदत्मतुः पञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौन्द्रं दत्मौ महाशङ्खं भीमकर्मावृकोदरः आनन्दविजयं राजा कुन्तिपुत्रो युधिष्ठिरः नकुलसहदेवश्च सुघोषामानि पुष्पकौ काश्यश्च परमेश्वश शिखण्डी च महारथा
दृष्टद्युम्नो विराटश्च सात्यकीश्च पराजितः द्रुपदो द्रौपदेयश्च सर्वस्य पृथिवीपते सौभद्रश्च महाबाहु शङ्खं दद्मो पृथक् पृथक् स घोषो धातराष्ट्रानं हृदयानि व्यदारयत् नाभश्च पृथिवीं चैव तुमुलो व्यानादयन् अता व्यवस्थितान् दृष्ट्वा धातारष्ट्रं कपिध्वजः प्रावृत्ते शस्त्रसंपाते धानुरुद्यम् न पाण्डवः ऋषिकेशं तदा वाक्यमिदम् महामहीपते अर्जुन उवाच सेनयोरुभयोर्मध्ये रथं स्थापायमेच्युत यावदेतं निरीक्ष्यहं योद्धुकामानवस्थितान् कैर्मया सह योद्धव्यम् अस्मिन् राणसमुद्यमे योच्यामानं न वेक्ष्यहं ये तत्र समागतः धातारष्ट्रस्य दुर्बोधे युधे प्रिया चिकीर्षव सञ्जय उवाच एवमुक्तो ऋषिकेशो बुधाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणः प्रमुखतः सर्वेषां च महीक्षितम् उवाच पातपश्येतं समवेतं कुरुनिति तत्रापश्य स्थितां पाता पितॄणाता पितामहान् आचार्यां मतुलां भ्रातॄन् पुत्रां पौत्रान् सखींस्तथा श्वशुरान् सुहृतश्चैव सेनयोरुभयोरपि तान् समीक्ष्य स कौन्तेय सर्वान् बन्धूनवस्थितान् कृपया परया विश्वो विशिद्धमिदमब्रवीत् अर्जुन उवाच ऋष्वेमं स्वजनं कृष्ण युयुत्सं समुपस्थितम् सिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गन्धिवां संसते हस्तात्वक्षैव पारितह्यते न च शक्नोम्यवस्थातुं भ्रमति वाच मे मनः निमितानि च पश्यामि विपरीतानि केशव न च श्रेयोऽनुपश्यामि हत्वा स्वजनमाहवे न कङ्क्षे विजयं कृष्ण न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगाय जीवितेन वा एष माते कङ्क्षितं नो राज्यं भोगा सुखानि च दैमे अवस्थिता युद्धे प्राणं त्यक्त्वादनन्द च आचार्या पितरा पुत्रा सदैव च पितामह मातुलाश्च सुधा पौत्रा श्याला सम्बन्धिनस्तथा एतं नाहन्तुमिच्छामि ज्ञातोऽपि मधुसूदन अपि त्रैलोक्य राजस्य एतो किं नो मयि कृते निहत्य धातराष्ट्रन्न कर्मेति स्याश्चनार्दन पापमेवाश्च यदास्मान् अद्वैतनतटायिनः तस्मान्नः वयं हन्तुं धातराष्ट्रं सबन्धवान् स्वजनमेकतं हत्वा सुखेन स्याम माधव यद्यव्येतेन पश्यन्ति लोभापहत चेतसः कूलक्षया कृतं दोषं मित्रद्रोहे च पाठकं कथं न ज्ञेयमस्मभिः पापारस्मन्निवर्तितुं कूलक्षया कृतं दोषं प्रपश्यद्भिर्जनार्दन कूलक्षये प्रणश्यन्ति कुलधर्मा सनातनः धर्मे नास्ति कुलं कृष्णम् अधर्मभिभवत्युत अधर्माभिभवत् कृष्ण प्रदुष्यन्ति श्रीषु दुष्टसुवर्ष्णया जयदेव शङ्करैव कुलाज्ञानं कुलस्य च पतन्ति पितरो येषं लुप्तबिन्दोरकक्रियः दोषैरेतैः कुलाघ्नानं वर्णशङ्करकारकैः उत्सज्यन्ते जातिधर्म कुलधर्माश्च शाश्वतः उत्सन्न कुलधर्मानं मनुष्यानं जनार्दन नरकनियतं वासो भवतीत्यनुशुश्रुम अहो पाता महापापं कर्तुं व्यवस्थिता वयं यद्राज्यसुखलोभेन हन्तुं स्वजनमुच्यतः यदि मम प्रतीकारम् अशस्त्रं शस्त्रपाणय धातरस्त्रारनेहान्युस्तमे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुन शङ्के रातोपस्थमुपाविशत् विसृज्य साशरं चापं शोकसंविघ्नमानसा इति श्रीमहाभारते शतसहस्रयं संहितायां वैयासिक्यं भीष्मपर्वणि श्रीमद्भगवद्गीतासु ब्रह्मविद्यायां योगशास्त्रे
अर्जुन विषाद योग नाम प्रथमो अध्याय अथा तृतीय अध्याय सांख्य योग संजय उवाच तं तथा कृपया विश्रम अश्रु पुनः कुलेक्षणं विश्रान्तं इदं वाक्यं उवाच मधुसूदन श्रीभगवानुवाच कुतस्मादस्मदमिदं विषमेशमुपस्थितम् आनार्यचुस्तमस्वर्ग्यम् अकीर्तिकारमर्जुन क्लैर्गमस्माकमापाता नैतत्त्वयोपपद्यते क्षुद्रम् हृदय दौर्बल्यम् त्यक्त्वो तिष्ठा परं तपः अर्जुन उवाच कथं विश्वं महं शङ्के द्रोणं च मधुसूदन ईश्वरे प्रत्युच्यामि पूजाः परिशूदन गुरुं नमत्वा हि महाशुभवन श्रियो भुक्तं वैक्ष्यामपि अलोके हात्वादकामस्तु गुरुमि हैव पुंजीय भोगमनुविरं प्रतिज्ञां न चेत वितारतरन्नुगरियो या वाजये मनदिवानो जयेयुः राज्यं सुरनामपि चाधिपत्यं सञ्जय उवाच एवम् उपार्षि केशं गुदा केशा परन्तप नायोच्छैति गोविन्दमुक्ता तृष्ण्यं बभूवः तमुवाच ऋषिकेशा प्रहसनीय भारत सेनयोरुभयोर्मध्ये निशितं तं निदं वाच श्रीभगवानुवाच अशोचनन्वशोचस्त्वं प्रज्ञावादंश्च भाषसे गाता सुमगता सुश्च नानुशोचन्ति पण्डितः न त्वैवाहं च तु नाशं न त्वं नेमे जनाधिपः न चैव न भविष्यामः सर्वे वयं मता परं देहस्मिन्यथा देहे कौमारं जौवनं जरा तथा देहान्तरा प्राप्तिर्वीरसप्रनमूयते मात्रस्पाशस्तु कौन्तेय श्रीकृष्णसुखदुःखदः अगामपायिनो नित्यं संस्थितेक्षस्वभारतः यान्तिनागतयन्त्येते पुरुषं पुरुषर्षभ सामधुकसुखं धीरं समृतत्वाय गतपते न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोस्तानयो सत्त्वदर्शिभिः अविनाशी तु तद्विधि येन सर्वं निदं कृतम् विनाशमभिनश्यस्य न कश्चित् कर्तुमर्हति अन्तर्वन्तै मे देहा नित्यस्योक्ता शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युधस्य भारत येनं वेति अन्तरं यस्तेन मन्यते हतम् उभौतौ न विजानीतो नयं हन्ति न हन्यते न जायते व्रियते न कदाचित् नयं भूत्वा भावितव न भूया वेदाविनाशिनं नित्यं मज्जमव्ययं कथं स पुरुषवाता कं घातयति हन्तिकं वसंसि जिनानि यथा विहाय न वा निगृह्णाति नरोपराणि तथा शरीराणि विहाय जिनानि अन्यानि शम्याति नवानि देहि नैनं छिन्दन्ति शस्त्राणि नैनं छिन्दन्ति भावका न चैनं क्रीडयन्त्यापो न शुश्रयाति मारुता अचेद्योऽयं मदाद्योऽयं हठेद्योऽशस्य एव च नित्यं सर्वगतस्थानुरचालोऽयं सनातनः अव्यक्तोऽयं चिन्त्योऽयं अविकारोऽयं युच्यते तस्मादेवं विदित्वैनं ननु शोचितुमर्हसि आधा चैनं नित्याजातं नित्यं वा मन्यसे मृतं तथापि नैवं शोचितुमर्हसि जतस्य हि ध्रुवो मृत्यु ध्रुवं जन्मामृतस्य च तस्मात् परिहार्यते न त्वं शोचितुमर्हसि अव्यक्तदीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिदनन्येव तत्र का परिदेवना कश्चार्यवत्पश्चिति कश्चिदेनम्
आश्चर्यवद्वदाति तथैव चान्या आश्चर्यवच्चैनमनश्रृणोति सर्वम्यनं वेद न चैव कश्चित् देहि नित्यम् अवद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि कथं शुचित्वमर्हसि स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधियुज्यत्सेवान्यत् क्षत्रियस्य न विद्यते यदृच्छया च पापानं स्वागतवारमपावृतं सुखिना क्षत्रिया पाता लभन्ते युद्धमीदृशम् आता चेतमिमं धर्म्यं संग्रामं न करिष्यसि तथा स्वधर्मकीर्तिं च हित्वा पापावाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययम् संभावितस्य चाकीर्ति मरणारतिरिच्यते भयाद्राणादुपारतं मंस्यन्ति त्वां महारथा येषं च त्वं बहुमातो भूत्वा यस्यासि लाघवम् आवाच वदंश्च बाहून् वदिष्यन्ति तवाहिता निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेयाद्युक्ताय कृतनिश्चया सुखदुःखे समे कृत्वा लभालभौ जयाजयौ ततो युद्धाय युज्यस्व नैवं पापामवाप्स्यसि शङ्के बुद्धिर्योगे शीनो बुद्ध्या युक्तो जया पाता कामबन्धं प्रहास्यसि व्याविक्रमनाशोऽस्ति प्रत्यवयो न विद्यते स्वल्पमप्यस्य धर्मस्य प्रायते महतो भयात् व्यव्यासयात्मिका बुद्धिरेकया गुरु नन्दना बहुशाकायनन्तश्च बुद्धाय अव्यवसायिनाम् यामिमां पुष्पितां वाचं प्रपद्यन्त विपश्चिता वेदवादार्ता पाठ नान्यदस्तीति वादिना कामात्मानः स्वकपरा जन्म कर्म फलप्रदां क्रियाविशेष बहुलां भोगैश्वर गतिं प्रति भोगैश्वर प्रसक्तानं तया परितचेतसां व्यव्यासयात्मिका बुद्धि समाधौ न विधीयते त्रैगुण्या विषया वेदा निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो नित्यसत्त्वस्थो निर्योगक्षेमात्मवान् यावानात्ता उदापाने सर्वत्र संप्लुतो रखे तावान् सर्वेषु वेदेषु ब्रह्मणस्य विजानतः कर्मण्येवाधिकारस्ते ममा फलेषु कराचन मा कर्म फल हेतुर्भूर्मा च सङ्गोऽस्त्व कर्माणि योगस्य कुरु कर्माणि सङ्गं त्यक्त्वा रञ्जया सिद्ध्या सिद्ध्यो समो भूत्वा समत्वं योग उच्यते दूरेण यवरं कर्म बुद्धि योग धनञ्जया बुधौ शरणमन्विचा कृत्पन फल हेतव बुद्धियुक्तो जातिह उभे सुकृत दुष्कृते तस्माद्योगाय युज्यस्व योग कर्म सुकौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्म बन्ध विनिर्मुक्तः फलं गच्छन्त्यनामयम् यदाते मोह कलिलं बुद्धिर्व्यतितरिष्यति तदा गन्तासि निर्वेदं श्रुतस्य श्रुतस्य च श्रुतिप्रतिपम्नाते यदा स्थस्यति निश्चला समाधावचला बोधिस्तदा योगम् अवाप्स्यसि अर्जुनौ वाच स्थितप्रज्ञस्य का भाषा समाधिष्ठस्य केशव स्थिताभि किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच प्रजाति यदा कामान् सर्वान् पासं मनोगतान् आत्मन्येवात्मना तुष्टस्थितप्रज्ञास्तदोच्यते दुःखेष्वनुद्विग्ना मनः सुखेषु विगतः स्पृहा वीतरागाभया क्रोधा समाधिर्मुनिरुच्यते यः सर्वत्र न विस्मेयः सतत् प्राप्य शुभाशुभं न विनन्दति न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता या न संहरते चायं कुर्मोऽङ्गमिव सर्वशः इन्द्रियानिन्द्रियार्थेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता विषाय विनिवर्तन्ते निराहारस्य देहिना रसवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चिता इन्द्रियाणि प्रमादीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वाशेयस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ज्ञायतो विषयान् पुंसा सङ्गस्तेषु उपजायते
संघा संजायते कामा कामा क्रोधो अभिजायते क्रोधात् भवति सम्मोहा सम्मोहा स्मृति विभ्रमा स्मृति भ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यति राग द्वेषाभियुक्तैस्तु विषयानिन्द्रियैश्चलम् आत्मवशै विधेयात्मा प्रसादमधिगच्छति सर्वदुःखानां हानिरस्योपजायते प्रसन्नचित्तसोऽयशुबुद्धिप्रयावतिष्ठते नास्ति बुद्धिर्युक्तस्य न च युक्तस्य भावना न चाभावयता शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां निचरतां विधीयते तस्याहरति प्राज्ञं वायुर्नावमिमां भवति तस्माद्यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि निर्यातेभ्यस्तस्य प्रज्ञा प्रतिष्ठिता यनीश सर्वभूतानां तस्यां जगति संयामि यस्यां जगति भूतानि समीश पश्यसो मुने अपूर्यमानं चला प्रतिष्ठं समुद्रमपाप्रवशन्ति यदा तद्वाक्यमयं प्रविशन्ति सर्वे सशक्तिमनोति न कामकामि विहाय कामः सर्वां पुमां शरति निष्प्रिया निर्मामो निरहंकारा स शान्तिमधिगच्छति एष ब्रह्मी स्थितिपाता नैनं प्राप्य विमोयति स्थित्वस्यमन्तकाले अपि ब्रह्म निर्वाणं पृच्छति अथ तृतीयो अध्यायः कर्मयोगः अर्जुन उवाच जयासि चित्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव व्यमिश्रयेण वाक्येन बुद्धिर्मोहायसिव मे तदेकं बाल निश्चित्य येन श्रेयोऽहमाप्नुयां श्रीभगवान् उवाच लोके अस्मिन् त्रिविधा निष्ठा पुरा प्रोक्ता मया निधा ज्ञानयोगेन संज्ञानं कर्मयोगेन योगिनं न कर्माणम् अनारम्भं नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यासनादेव सिद्धिं समाधिगच्छति नहि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत् कार्यान्तेऽवशा कर्म सर्वप्रकृतिजयगुणैः कर्मेन्द्रियाणि संयम्याय आस्ते मनसा स्मरम् इन्द्रियातमविबोधात्मा मिथ्याचारा सरुच्यते यस्मिन्द्रियाणि मनसा नियम्य रभते अर्जुन कर्मेन्द्रियाय कर्मयोगमसक्तसा विशिष्यते नियतं कुरु कर्म त्वं कर्म ध्यायो य कर्मणः शरीर यत्र पीचते न प्रसिद्ध्येत कर्मणः यद्यत्तत्कर्मणो अन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गा समाचर सह यज्ञ प्रजा सृष्ट्वा पुरोवाच प्रजापति अनेन प्रसविष्य त्वं नेश्वो सृष्ट कर्मदुत् देवं भवयतामेन ते देव भवयन्तु वः परस्परं भवयन्त श्रेया परमवक्ष्यत इष्टान् भोगं हि वो देवा दस्यन्ते यज्ञभाविता तैदत्तं न प्रदायेभ्यो यो भुङ्क्तिस्ते न एव स यज्ञाशिष्टसि न सन्तो मुच्यन्ति सर्वखिल्विषये भुञ्जाति त्वगं पाप आत्मकारणात् आनात् भवन्ति भूतानि पर्जन्यरन सम्भवा यज्ञात् भवति पर्जन्यो यज्ञकर्म समुद्भवः कर्म ब्रह्मोद्भवं विधि ब्रह्मक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं ननुवर्तयति हयः अगायोरिन्द्रियारामो मोघं पातश्च जीवति यस्वात्मरतिरेव स्यादात्मा तृप्तश्च मानवः आत्मन्यैव च सन्तुष्टस्तस्य कार्यं न विद्यते नैव तस्य कृतेनातो न कृतेनेह कश्चन न चस्य सर्वभूतेषु कश्चिदात्तागपाश्रया यस्मादशक्त सततं कार्यं कर्म समाचर अशक्तो यचरं कर्म परमाप्नोति पुरुषः कर्मैव हि संसिद्धिं नास्तिजनकार्यः लोकसङ्ग्रामेवापि सम्पश्यं कर्तुमर्हसि
यद्यदाचरति श्रेष्ठस्तत्तदेव तरोचनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पादस्य कर्तव्यं त्रिषु लोकेषु किञ्चन न वक्तम् अवक्तव्यं वात एव च कर्मणि यदि अहं न वार्तेयं जातु कर्मण तन्द्रिता मम आत्मनु वर्तन्ते मनुष्य पात सर्वशः उच्छिदेयुरि मे लोका न कुर्यं कर्म चेदहं शङ्करस्य च कर्तस्यामुपानान्यं मिमा प्रजा सकता कर्म न विद्वंसो यत कुर्वन्ति भारत कुर्यात् विद्वंसदासक्तश्चिकीर्षु लोकसङ्ग्रहम् न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां चोषायेत् सर्वकर्माणि विद्वं युक्ता समाचरं प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कारविमूढात्मा कर्तानीति मन्यते तत्त्वावितु महाबाहो गुणकर्मविभागयो गुणगुणेषु वर्तन्त इति मत्वा न सज्यते प्रकृते गुणसम्मुधा सज्जन्ते गुणकर्मसु तदा कृष्णविदो मन्दं कृष्णविना विचालये मयि सर्वाणि कर्माणि सन्न्यस्याध्यात्मचेतसा निराशिर्य ममो भूत्वा युद्धस्व विगतज्वरा देवे मातम् इदं नित्यम् अनुतिष्ठन्ति मानवः सदावन्तो अनुसूयन्तो मुच्यन्ते ते अपि कर्मभिः यद्वेतदभ्यसूयन्तो ननुतिष्ठन्ति मे मतम् सर्वज्ञानविमुदं संविलीनस्तं चेतसः चेतसे स्वस्य प्रकृतिज्ञानवानपि प्रकृतिज्ञाति भूतानि निग्रहं किं करिष्यति इन्द्रियास्यन्द्रियास्याति रागद्वेषो व्यवस्थितौ तयो न वाशमागच्छेत् यस्य परिपन्थिनौ श्रेयं स्वधर्म विगुणा परधर्मात्सनुष्ठिता स्वधर्मे निरनं श्रेया परधर्मो भयावह अर्जुन उवाच अथ केन प्रयुक्तोऽयं पापं चरति पुरुषः अनिच्छमपि वर्ष्णेया बलादिव नियोजिता श्री भगवान् उवाच काम एष क्रोध एष रजतनसमुद्भव नाशनो महापाप्नो विद्यैनमिह वैरिणं धूमेन प्रियते बाह्यता दर्शमलेन च यतो विनावृतो गर्भस्ततदेनैरमावृतम् आवृतं ज्ञानमेतेन ज्ञानिन नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेणानलेन च इन्द्रियाणि मनोबुद्धिरस्यादिष्टानमुच्यते एतैर्विमोह यत्येष ज्ञानमवृत्तदेहिनां तस्मात्त्वमिन्द्रियान्यादौ नियम्य भारतर्षभ पाप्मानं प्रजयेनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि परं ज्ञाहुरिन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धियो बुद्धे परतस्तु सः एवं बुद्धे परं बुद्ध्वा संस्तव्यात्मनात्मना जये शत्रुं महाबाहो कामरूपं दुरादृशम् इति श्रीमापरमेशसहस्रशंशयं वैश्यं विश्वपर्वणि शमपर्वगीतमुपनिषत्सु ब्रह्मविद्यायोगशास्त्रे श्रीकृष्णार्जुनसंवादे चतुर्थाध्यायः ज्ञानयोगः श्रीभगवानुवाच एवं वेवस्वते योगं प्रोक्तवानहमव्ययम् वेवस्वान् मनवे प्राह मनुरिक्ष्वातवे ब्रवीत् एवं परम्परा प्राप्तम् इमं राजर्षयो योगिदुः सकाले देहमाता योगनष्टपरन्तपा स एवायं मया त्यज्य योग प्रोक्ता पुरातना भक्तोऽस्ति मे शका चेति रहस्यम् एतदुत्तमम् अर्जुन उवाच अपरं भवतो जन्म परं जन्माविवस्वतः कथं मे तद्विजानीयं त्वमादौ प्रोक्तवानिति श्रीभगवान् उवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यामेव सर्वाणि न त्वं वेतातरं तप अजोऽपि सन्नवयात्मा भूतानमीश्वरोऽपि सन् प्रकृतिष्वानिष्ठाय सम्भवयात्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युक्तानां धर्मस्य तदात्मनं सृजाम्यहं परिम्लानाय साधूनां विनाशाय च दुष्कृतम्
धर्म संस्थापनाय संभवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति ततः त्यक्त्वा देहं पुनः जन्म नेति ममेति सोऽर्जुन वीतराग भय क्रोध मन्माया मां पाश्रितः भावो ज्ञान तपस्या भूतमद्भावमागतः ये यतामां प्रपद्यन्ते तं सचैव भजाम्यहम् महावर्मन वर्तन्ते मनुष्य वात सर्वशः कांक्षन्ता कर्मणां सिद्धिं यजन्त ये देवताः क्षिप्रमि मनुष्ये लोके सिद्धिरोऽधिकर्म च चतुर्वादं मया सृष्टं गुणकर्म विभागशः तस्या कर्तारमापि मम विद्याकर्तारमव्ययम् न मां कर्माणि लिप्यन्ति न मे कर्म फले स्प्रिया इति मां यो विजानाति कर्माभिर्न सपद्यते कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वै पूर्वतरं कृतं किं कर्म किमकर्मेति कावयोऽप्यत्र मोहितः प्रत्ये कर्म प्रवक्ष्यामि यद्यात्रमोक्ष्यसे शुभा कर्माणोऽपि बोधव्यं बोधव्यं चापि कर्मणः अकर्माणश्च बोधव्यं गाहना कर्मणो गतिः कर्मण्यकर्मया पश्येद कर्मणि च कर्मयः स बुद्धिमान् मनुष्येषु स युक्तकृत्स्नकर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जितः ज्ञानाग्निदग्धकर्माणं तमाहुपण्डितं बुधः त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मन्नपि प्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशयत्तचिन्तात्मा त्यक्त्वा सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषं यदृच्छलाभसन्तुष्टो त्वन्त्वातीतो विमत्सरः समासीदाभसिद्धौ च कृत्वापि न निभज्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसा यज्ञायचर्तकर्म समग्रं प्रविलीयते ब्रह्मात्मानं ब्रह्महाविर्ब्रह्माग्नौ भ्रमणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्म समाधिना एवमेवापरियज्ञं योगिना परिपासते प्रमाग्नावपरियज्ञं यज्ञेन व्योपजुहति श्रोत्रादीनिन्द्रियान्ये संयमाग्निषु जुहति शब्दादि विषयानन्या इन्द्रियाग्निषु जुहति सर्वानिन्द्रियाणि कर्माणि प्राणकर्माणि चापरे आत्मा संयम्य योगाग्नो जुवाति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञ योगयज्ञस्तथापरे स्वध्याया ज्ञानयज्ञश्च यताय संशिता व्रतः अपाने जुवति प्राणं प्राणे अपानं तथापरे प्रणापानागतिरुद्वा प्राणायामपरायणः अपारे नियताहार प्राणं प्राणेषु जुवति सर्वेभ्यते यज्ञविदो यज्ञकल्मषः यज्ञाशिष्टमृतो भोजो यान्ति ब्रह्म सनातनं नायं लोकोऽस्य यज्ञस्य कृतोऽन्य पुरुषोत्तमा एवं बहुविध यज्ञवितः ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयं द्रव्यं मया यज्ञज्ञानयज्ञ परं तप सर्वं कर्माखिलं पात ज्ञाने परिसमाप्यते तद्विधि प्रतिपातेन परिप्रश्नेन सेवया पदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिना यज्ञात्वा न पुनः मोहम् एवं यस्यासि पाण्डव येन भूतन्यशेषेण द्रक्ष्यस्यत्मन्नतो मयि अपि चेरसि पापेभ्यः सर्वेभ्यः पापकृतमा सर्वं ज्ञानप्लवेनैवाभिर्जिनां सन्तरिष्यसि यदैधंसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निसर्वकर्माणि भस्मसत् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धाकरेणात्मानि विन्दति श्रद्धवान् लभते ज्ञानं तत्पारसंयतेन्द्रियः लब्ध्वा परां शन्तिं चिरेणाधिगच्छति आज्ञश्च शरदानश्च संशयात्मविनश्यति नयं लोकोऽस्ति न पारो न सुखं संशयात्मनः योगसंन्यस्तकर्माणं ज्ञानसञ्चिन्न संशयम् आत्मवन्तं न कर्माणि निबध्नति धनञ्जय
तस्माद् अज्ञान संभूतं मृतं ज्ञानासिनात्मनः चित्वैनं संशयं योगं मतिष्ठ तिष्ठ भारत इति श्रीमहाभारते शतशास्त्रं संहितायां वैशिखं शिष्यपर्वणि श्रीमद्भगवद्गीतोपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे ज्ञानयोग नाम चतुर्थोऽध्यायः अथ प्रथमोदयः संन्यासयोगः अर्जुन उवाच संन्यासं कर्म नाम कृष्ण पुनः योगं च संशसि यश्रेयेतयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवान् उवाच संन्यास कर्मयोगश्च निःश्रेयश्च करा उभौ तयोश्च कर्म संन्यास कर्मयोगो विशिष्यते ज्ञेयास नित्यसंन्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्ययोग पृथग्बाला प्रवद्यन्ति न पण्डिताः एकमप्यस्थितः सम्यक् उपयोगो विद्यते बलम् यच्छङ्क्यै प्राप्यते स्थानं तद्योगैरपि गम्यते एकं संख्यां च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखं मर्तुं मयोगतः योगयुक्तो मुनिर्ब्रह्मा न चिरेणानि गच्छति योगयुक्तो विशुद्धात्मा विचित्तात्मा चितेन्द्रियः सर्वभूतात्मा भूतात्मा कुर्वन्नपि न लिप्यते नैव किञ्चित् करोमीति युक्तो मनेत तत्त्ववित् पश्यन् शृण्वन् स्पृशन् शीघ्रन् नश्नन् गच्छन् शपन् श्वसन् प्रलापं वृषुचन् गृह्णन्निमिषं निमिषन्नपि इन्द्रियानिन्द्रियातेषु वतन्त इति धारयन् ब्रह्मण्यादाय कर्माणि सङ्गं त्यक्त्वा करोति या लिप्याते न स पापेन पद्मपत्रं निवाम्भस कयेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिना कर्म कुर्वन्ति सङ्गं त्यक्त्वा अशुद्धये युक्ता कर्मा फलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम् अयुक्ता कामकारेण फले सुप्तो निबध्यते सर्वकर्माणि मनसा संयस्यस्ते सुखं वशि नावद्वरे पुरे देहि नैव कुर्वन् न कारयम् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभो न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नागते कस्यचित् पापं न चैव सुकृतं विभो अज्ञानेन कृतं ज्ञानं तेन मुयन्ति जन्तवः न तु तदज्ञानं येषं न सिद्धमात्मनः येषमतिद्वयज्ञानं प्रकर्षयाति तत्परं तद्बुद्धयः सदात्मानस्तं निष्ठसत्परायणः कथन्त्य पुनरावृत्तिं ज्ञाननिधूतकल्मषः विद्याविनाय सम्पाने ब्राह्मणे गाविहस्तिनि शूनि चैव स्वपाके च पण्डितसामदर्शिनः इहैव तै चित्तः सर्वो येषां सम्ये स्थितं मनः निर्दोषं हि समं ब्रह्म तस्मात् प्रमाणिते स्थितः न प्रारिष्यत् प्रियं प्राप्य नो द्विजत् प्राप्य च प्रियम् स्थिरबुधिरसम्मूढो ब्रह्म विद्ब्रह्मणि स्थितः बाह्यास्पर्शिष्य सक्तात्मा विन्दत्यात्मानि यत्सुखम् स ब्रह्म योगयुक्तात्मा सुखम् अक्षरमुत्कृते यि संस्पर्शजा भोग दुःखजो न एव ते आद्यन्तवन्तकौन्तेयाते बुध शक्नोति एव यस्सो त्वं प्रक्षरिरामिमोक्षः कामकृतोद्भवं वेगं स युक्त स शुकी नरः योऽन्त सुखान्त आराम सथन्त ज्योतिरेव स योगी ब्रह्म निर्वाणं ब्रह्म भूतो अधिगच्छति लभन्ते ब्रह्म निर्वाणं ऋषयाक्षिणकल्मषा छिन्नद्वैतायतात्मानः सर्वभूतहिते रतः कामक्रोधवियुक्तानां यातिनं यत् चेतसाम् अभितो ब्रह्म निर्वाणं वदते विरितात्मनं स्पर्शं कृत्वा बहिर्वायं चक्षुश्चैवन्तरे भ्रुवो प्रणापानौ समो कृत्वा न सम्यन्तारचारिणौ यदिन्द्रियमनोबुधिर्मुनिर्मोक्षपरायणः विगते च भया क्रोधो यः सत्तमुक्त एव स भोक्तरं यज्ञतपासां सर्वलोकमहेश्वरम्
सुविदं सर्वभूतानां ज्ञातवान् शान्तिं पृच्छति इति श्रीमहाभारते शतसहस्रयं संहितायां वैशिक्यं भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायोगोपनिषत्सु पञ्चमोऽध्यायः अर्थसस्नोऽध्यायः ध्यानयोगः श्रीभगवानुवाच अनाशिष्ट कर्मफलं यमं कर्म करोति यः सत्संन्यासी च योगी च निरागीर्न चाक्रिया यं संन्यासमिति प्रभुर्योगं गम्भीरिपालव न हि संन्यस्य सङ्कल्पो योगी भवति कश्चन अनुरुक्षो मुनिर्योगं कर्मकारानुच्यते योगारूढस्य तस्यैव समाकारानुच्यते यदाहीनेन्द्रियादेशो न कर्म संसज्यते सर्वासङ्कल्पसन्न्यासी योगारूढस्तोच्यते उदारेत् आत्मनात्मानं दात्मानमवसादये आत्मैव यन्मनो बन्धुरात्मैव ऋतुरात्मनः बन्धुरात्मनस्तस्य येनात्मैवात्मना चिन्तः अनात्मनस्तु शत्रुत्वे वर्तेतात्मैव शत्रुवात् जितात्मना प्रशान्तस्य परमात्मा समाहितः शीतोष्णसुखदुःखेषु दतामनापमानयोः ज्ञानविज्ञानतृप्तात्मा कुतस्थो विजितेन्द्रिया युक्ता इत्युच्यते योगी सामलोस्तस्म कञ्चन सुहृन्मित्रायुदासेन मध्यस्थक्लेशबन्धुषु सदृष्टपि च पापेषु समबुद्धिर्विशिष्यते योगी युज्जिता सततम् आत्मनं रास्ति स्थिता एकाकेयत चित्तात्मा निराशिर परिग्रह शुचौ देशे प्रतिष्ठाप्या स्थिरं नासानमात्मना न त्यूरचं न तीनीचं जैलाजिना कुशोत्तरं तत्रैकाग्रं मना कृत्वा यथाशितक्रियाक्रिया उपाविश्य सने युज्यान् योगम् आत्मा विशुद्धये समं काय शिरोग्रीवं धारयन् अचलं स्थिरः सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशन्तात्मा विगताभिर्ब्रह्मचारी प्रतिष्ठितः मानसंयम्यमश्चित्तो युक्त आसीत्तमत्परः युञ्जन्नेवं सदात्मानं योगी नियतमानसः शान्तिं निर्वाणा परमां मत्संस्तमाधिगच्छति न ध्याश्नतस्तु योगोऽस्ति न चैकन्तमनाश्नतः न चास्ति स्वप्नशीलस्य अर्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावघोरस्य योगो भवति दुःखः यदा विनियतं चित्तम् आत्मन्येव वसिष्ठते निष्प्रिय सर्वकामेभ्यो युक्त इत्युच्यते तदा यदा योगिनो यत्र चित्तस्य युञ्जत योगमात्मना यत्रोपरमते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात्मानि पश्यति सुखम् अत्यन्तिकं यत्तद्बुधिग्रयामतीन्द्रियं वेति यात्रा न चैवायं चित्तश्चराति तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं तथा यस्मिन् स्थितो न दुःखेन गुरुनापि विचाल्यते तं विद्या दुःखसंयोगावियोगं योगसङ्गितं स निश्चयेन योक्तव्यो योगो निर्भिन्नचेतसा सङ्कल्प प्रभवान् कामं त्यक्त्वा सर्वानशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैः शनैरुपरमेत् बुद्ध्यादिति गृहीतया न किञ्चिदापि चिन्तये यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततः सतो नियम्यैतदात्मन्यैवावसन्नयेत् प्रशान्तमनसंज्ञेन योगिनं सुखमुत्तमम् उपैति शान्तराजसं ब्रह्मभूतमकल्मषां युञ्जन्नेवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखमाश्नुते सर्वभूतास्तमात्मानं सर्वभूतानि चात्मनि
शिक्षते योग युक्तात्मा सर्वत्र समसंचनः यो मम पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूतस्थितं यो मम भजत्येकत्वमास्थितः सर्वत्र वर्तमानोऽपि स योगी मयि वर्तते आत्मोपाम्येन सर्वत्र समं पश्यति योऽर्जुन सुखं वयानि वा दुःखं स योगी परमो मतः अर्जुन उवाच योगं योगस्त्वया प्रोक्ता सम्येन मधुसूदन एतस्याहं न पश्यामि चञ्चलत्वा स्थितिं स्थिराम् चञ्चलमि मना कृष्णा प्रमाति बलवाद्रितं तस्यां निग्रहं मन्ये वयोरिव सुदुश्चरम् श्रीभगवान् उवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन कौन्तेय वैराग्येन च गृह्यते असंयतात्मना योगो दुष्प्राप्य इति मे मतिः यस्यात्मना तु यतता शक्यो वक्तुमुपायतः अर्जुन उवाच अयत्रिशतयोपेतो योगश्चरितमासः अप्राप्य योगसंसिद्धिं का गतिमिष्ण गच्छति कश्चिन्नोपाय विभ्रष्टश्चिनाभ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणापथि एतं मे संशयं कृष्णा चेतुमर्यस्य शेषतः वरतन्य संशयस्य चेतनयुपपद्यते श्रीभगवानुवाच पाकमेवेहनामुत्रा विनाशस्य विद्यते नैकज्ञानकृत् कश्चित् दुर्गातिं तात गच्छति प्राप्य पुण्यकृतं लोकं दुषित्वशति सः सुजनं श्रीमतं गेहे योगभ्रष्टोऽपि जायते अथाव योगिनमेवाकुले भवति धीमतम् एतदि दुर्लभातरं लोके जन्म यदीदृशं तत्र गुरिसंयोगं लभते पौर्वदेहिकं यतं ये चतुर्थो भूयसिद्धो पूर्णनन्दन पूर्वाभ्यासेन तेनैव रियते यमशोऽपि सः जिज्ञासुरपि योग्यस्य शब्दभ्रमापि वर्तते प्रयत्नाद्यतमानस्तु योगि संशुद्ध किल्बिषः अनेकजं न संसिदा ततो यदि परा गतिः तपस्विभ्यो अधिको योगी ज्ञानिभ्योऽपि मतोऽधिका कविभ्यश्चाधिको योगी तस्माद् योगी भवर्जुन योगिनामपि सर्वेषां मद्गतिनान्तरात्मना श्रद्धवान् भजते यो मां समे युक्ततमो मता इति श्रीमहाभारते शतसहस्रयं संहितायां वैशिष्ट्यं भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णसंवादे ज्ञानयोगनामशास्त्रोऽध्यायः अथ सप्तमोऽध्यायः विज्ञानयोगः श्रीभगवानुवाच मया शक्तं मनापत्र योगं युञ्जन्मराश्रयः असंशयं समाग्रमं यथा यस्यासि तत्शिनु ज्ञानं तेऽहं स विज्ञानम् इदं वक्ष्यामि शेषतः यज्ज्ञात्वा नेह भूयोऽन्यत् ज्ञातव्यमावशिष्यते मनुष्याणां शास्त्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चिन् मां वेति तत्त्वतः भूमिरपो नलो वायुखं मनोर्बुद्धिरेव च अहङ्कार इति अयं मे भिन्ना प्रकृतिरश्चद अपारेयं नितस्वान्यं प्रकृतिं विधि मे परां जीवभूतं महाबाहो ययेदं धार्यते जगत् एतज्जोनीनि भूतानि सर्वाणीत्युपधारय अहं कृष्णस्य जगत प्रभावप्रलयस्तथा मता पारतरं नान्यत् किञ्चिदस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मानिगणैव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूरय प्रणव सर्वभेदेषु शब्दके पौरुषं विशु पुण्योगन्धा पृथिव्यां च तेजस्यस्मि विभावशो जीवनं सर्वभूतेषु तपस्यस्मि तपस्विषु बीजमं सर्वभूतानां विधिपाता सनातनं
बुद्धिर्बुद्धिमतामस्मि तेजस् तेजस्विनामहम् बलवतां चाहं कामरागविवर्जितं धर्मविरुद्धभूतेषु कामोऽस्मि भारतर्षभा ये चैव सत्त्विका भावा रजसस्तामसश्च ये मकैरेति तां विदीर्णद्वयं तेषु ते मयि त्रिभिर्गुणं मयि भावैरेभि सर्वमिदं जगत् मोहितं न विजानाति ममेभ्यः परमव्ययम् देवेश गुणमयि मम मायाद्वत्यया ममेव ये प्रपद्यन्ते मायामेतान्तरन्ति ते न मां दुष्कृत्य नो मूर्धा प्रपद्यन्ते न राधमा मया पारितव्यासुरं भावमाश्रिता चतुर्विधा भजन्ते मां जना सुकृतिनोऽर्जुन आर्तो जिज्ञासु आतार्ति ज्ञानी च भरतर्षभा तेषां ज्ञानी नित्या युक्ता एका भक्तिर्विशिष्यते प्रियो हि ज्ञानिनो जातं मां स च मम प्रिया उदारा सर्व एवेति ज्ञानी त्वमेव मे मतम् आश्रिता स युक्तात्मा ममैव अनुत्तमं गतिं बहुनां ज्ञानमन्त्रे ज्ञानवं मां प्रपद्यन्ते वासुदेव सर्वमिति समात्मा सुदुर्लभा कमैस्तैस्तैरितज्ञाना प्रपद्यन्ते अन्यदेवता तं तं नियममाश्राय प्रकृत्या नियतस्वया यो योयाम्यं तनुं भक्ता सदयार्चितुमिच्छति तस्या तस्याचलं श्रद्धां तमेव विददाम्यहम् सदाया श्रद्धया युक्तस्तस्याराधानमिहते लभते च तथा कामं मयैव वीतानितां अन्तवर्तुपदं तेषां तद्भवत्यल्पमेरसां देवं देवयजो याति मद्भक्तयाति मामपि अव्यक्तं व्यक्तिमापानं मन्यन्ते मां बुद्धया परं भावं जानन्तो ममव्ययमनुत्तमं नाहं प्रकर्ष सर्वस्य योगमाया समावृत मूदोऽयं न विजानाति लोको मम चमव्ययं वेदां समतीतानि वर्तमानानि चर्जुन भविष्याणि च भूतानि मां तु वेद न कश्चन देशसमुद्रेण द्वन्द्वमुनेन भारत सर्वभूतानि सम्मोहं सर्गे यान्ति परन्तप येषां त्वन्तागतं पापं जनानां पुण्यकर्मणां ते द्वन्द्वमोहनिर्मुक्ता भजन्ते मां धृताव्रता जरामरणमोक्षाय मम श्रिताय तं त्यजे हे ब्रह्म तद्विदु कृत्स्नम् अध्यात्मं कर्म चाखिलम् सति भूतादिदैवं मां सति यज्ञं च ये विदुः प्रयाणकलिबीजामं पिबिद्युयुक्तचेतसा इति श्रीमहाभारते शतसहस्रयं संहितयं वयसिख्यं भीष्मपर्वणि श्रीमद्भगवद्गीतासुपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विज्ञानयोग नाम सप्तमो अध्यायः अथाष्टमो अध्यायः तारकब्रह्मयोगः अर्जुन उवाच किं तद्ब्रह्म किमध्यात्मं किं कर्म पुरुषोत्तम अधिभूतं च किं प्रोक्तम् आदिदैवं किमुच्यते अधियज्ञा कथं कोत्रादेः अस्मिन् मधुसूदन प्रयाणकाले चेकृतं येयोऽस्ति नियतात्मभिः श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावोऽध्यात्ममुच्यते भूताभावोद्भवाकारो विसर्गकर्मसंहिता अधिभूतं क्षरो भावा पुरुषश्चारिदैवतम् अधियोग्यं मामेवात्रा देहावृतां वा अन्तःकाले च मामेव स्मरं मुक्त्वा कलेवरं य प्रयाति स मद्भावं याति नास्त्यत्र संशयः यं यं वापि स्मरं भावं त्यजन्त्यन्ते कलेवरं तं तमिवरीति कौन्तेय सदा तद्भावभावितः तस्मात् सर्वेषु कालेषु ममानुस्मरयुध्य च मयर्पितमनोभूतिर्ममैव शस्य संशयः अभ्यासयोगयुक्तेन चेतसनान्यगामिना परमं पुरुषं दिव्यं याति पातान् चिन्तयन् कविं पुराणं मनुशासितारम्
अनुरणीयं च मनुस्मृत्यः सर्वस्य दत्तानं चिन्त्यरूपणम् आदित्यवर्णं तमसा परस्ता प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भृगोर्मध्ये प्राणमवेश सम्यक् सतं परं पुरुषमुपैति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्यातयो वीतरागः यदिच्छन्तो ब्रह्मचर्यं चरन्ति तदे पदं संग्रहेण प्रवक्ष्ये सर्वद्वाराणि संज्ञाम्य मनोरिः नियुध्य च मूर्ध्याध्यायात्मना प्राणम् अस्तित्व योगधारणम् ओमित्यैकक्षरं ब्रह्म व्याहरन्मामनुस्मरम् यप्रायाति त्यजं देहं सयाति परमां गतिम् अनन्यचेत सततं मां स्मरति नित्यशः तस्यां सुलभं पात नित्ययुक्तस्य योगिनः मामुपेत्य पुनर्जन्म दुःखालयं शाश्वतं न प्लुवन्ति मात्मना संसिद्धिं परमां गता अब्रह्मा भुवनं लोका पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तं महर्यद्ब्रह्मणो विधु रात्रिं युगसहस्रान्तं तिहोरात्राविदो जनः अव्यक्तव्यक्तया सर्वा प्रभवन्त्यः रागमे रात्रागमे प्रलीयान्ते तत्रैव्याव्यक्तसंज्ञाके भूताग्रामस एवायं भूत्वा भूत्वा प्रलीयते रात्रागमे अवशापात प्रभवत्यागरागमे परस्तस्मात्तु भावोऽन्यो अव्यक्तव्यक्तसनातनः यः सर्वेषु भूतेषु नश्यति न विनश्यति अव्यक्तोऽक्षर इत्युक्तश्च माहुः परमं गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषसपदापाताप्यप्त्यालभ्यस्त्वनन्यया यस्यान्तस्थानि भूतानि येन सर्वं विदं ततम् यत्राकाले त्वनावृत्तिम् आवृत्तिं चैव योगिना प्रयातयान्ति तं कालं वक्ष्यामि भरतर्षभा आग्निर्ज्योतिरः शुक्लषण्मासोत्तरायणं तत्र प्रयात गच्छन्ति ब्रह्म ब्रह्म विलोचना धूमो रात्रिस्तता कृष्णा षण्मास दक्षिणायनम् तत्र चन्द्रमसं ज्योतिर्योगी प्राप्य निवर्तते शुक्ला कृष्णे गतीयेते जगत शश्वते मते एकया यत्यनावृत्तिम् अन्याया वर्तते पुनः नैते श्रुति पदा जानं योगी मुयति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवर्जुन वेदेषु यज्ञेषु तपस्सु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् आचेति तत्सर्वमिदं विदित्वा योगी परं स्थानमुपैति चाद्यम् इति श्रीमहाभारते शतसहस्रयं संहितायां वैयस्कं भीष्मपर्वणि श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे तारकब्रह्मयोगनामाष्टमोऽध्यायः. Now this is the essence, the middle of the Gita. Therefore it's called Rajaguhya Yoga, this is secret. Ata navamo adhyayaha Rajaguhya Yogaha Sri Bhagavan Vacha Idam tu te guyatamam Pravakshyamyana suyave Jnanam vijnana sahitam Yajjyatva mokshase ashubhat Rajavidya Rajaguhyam Pavitramidam uttamam प्रत्यक्षवागमं धर्म्यं सुसुखं कर्तुम् अव्ययम् अशरदान पुरुषा धर्मस्य चापरन्तपा अप्राप्य मां निवर्तन्ते मृत्यु संसारवर्त्मनि मया दत्तम् इदं सर्वं जगत् अव्यक्तमूर्तिना मत्सानि सर्वभूतानि न चान्ते शवत्स्थिता न च मत्सानि भूतानि पश्यामि योगमैश्वरम् भूतब्रेण च भूतस्थमात्मभूतभावना यथा कश्चित्तो नित्यं वायु सर्वत्र गोमः तथा सर्वाणि भूतानि मत्सानित्युपरारय सर्वाभूतानि कौन्तेया प्रकृतिज्ञातिमामिकां
Kalpakshay punastani kalpato visrujamyam prakritim svama paschabhya visrujami puna puna bhuta gramam imam krishnam avasham prakrite vashat na chamam tani karmani nivardhanti dhananjaya udasina vadasinam asaktam teshu karmasu maya dyakshena prakriti sriyadesha chadacharam Etunani na kaunteya chakrati parivartate Namacharanti mamudha manushinta namashyam Param bhavam majananto mamahuta maheshwaram Mogasya moga karmano moga jnana vichetasa Rakshasi masurim cheva prakriti mohini ushita Mahatmanastu mampata daivim prakriti mashita Vajantyananya manaso yatva bhutarimabhyayam Satatam kirtayam tomam yatantascha vritavrata Namasyantascha mam bhaktya nitya yukta upasate Jnana yagena chapyane yajanto mam upasate Ekatvena pritakvena bhodana vishvato mukam Aham kraturam yakya svataham amavushadam Mantro aham name vajjam ahamadmiraham hurtam Vitamasya jagato matahata pitama Vedyam pavitram omkara riksamaya durevacha Gatir bhata praprusakshi nivasa sharanam suri Prabhava kalayastanam nidanam vijam avyayam Tapamyaham aham vashyam nigrinam utrijamicha Amritam chaiva mrityuscha sadasascha marjuna Kayagyamam soma paputa papa Yagyayirishna sargatim prantayante Te punyama satya surinda lokam Ashtanti digam diri deva bhogam Detam bhukta sarga lokam vishalam Kshine punyama ata lokam vishanti Evam kaigam manu prapana Gatagatam kama kamalakante Ananyas chintayam tomam yechajana paripasate Esham mitya viyuktanam yoga kshemam bahamyam Yevyamna devata bhaktya yachamte shatayamrita Nipimameva kaunteya yachamte amiti purvakam Amishara yajnanam bhokta cha prahureva cha Tatumama vijananti tatvena dascha vantite Nyanti deva vrata deva pritri nyanti pritri vrata Bhutani yanti bhuteja yanti madhyanino vimam Patram pushpam parantoyam yome bhaktya prayaschati Tadaham bhaktya varitam mashnami prayatatmana Yaskavarushya dashnasi yajurushi dadasi yal Yatapasya sikamdeya tatkurushya madarpanam Subhasubha palaireva mukshya sasya karma bandhanai Samyasa yoga yuktatma vimuktama vechasi Samaham sarvabhuteshu nametreshu vastinapriya Ye bhajanti tumam bhaktya maityuteshu chapyam Apichet suduracharo bhajate mamanyabhak Sadureya samantavya samyakravasito isha Chipram bhavati dharmatma shashashanti nigashati Kaundeya pati janai name bhaktya prashyati Mami patavya prashyataye Supapa jona Sriyo vaishyastata shudraste piyanti parangatim Kimpunna brahma punya bhakta rajashayaskata Anityama shukham lokam imam prapya vajasuma Mamma bhavamat bhakto madhyajimam namastu Mahivasyasyukvena matmanam varparayana Iti Shri Mahabharate satrasasayam samitayam Vasikyam vishvapadashimadavadita samarishatsu Brahmavidyayam yoga shastri shri krishna juna samavade Raja guyam yoga nama navarmo adhyaya Atatasamo adhyayaha Vibhuti yoga Shri Bhagavanu vacha Bhuyayiva mahabhaho Shri Bhagavanu vacha Yatayam priyamanaya Vakshami itakamyaya Nami vidushuragana Prabhavana maharshaya Ahamari devanam Maharshinam cha sarvasha Yoha majam anadicca
असम्बुदासमर्त्येषु सर्वपापै प्रमुच्यते बुद्धिर्ज्ञानं सम्मोहा क्षमा सत्यं दमा क्षमा सुखं दुःखं भवभावो भयं च वायमेव च अहिंसा सततं तुष्टिस्तपो दानं यशो यशः भवन्ति भावभूतानां मद्रा एव पृथक् विदः महर्षय सप्त पूर्वे चत्वारो मानवस्सदा मद्भावमनसा जातो येषां लोकायमाप्रचा एतद्विभूतिर्योगं च मम योगेति तदा स्वविकल्पेन योगेन युज्यते तत्त्वसंशयः अहं सर्वस्य प्रभवो मतः सर्वसमर्थते इति माता वचन्ते मां भूतभावसमन्वितः मच्चित्ता मत्कृता प्राणाः भूतयन्ता परस्परम् नित्यं तुष्यन्ति च मनति च एषां सततयुक्तानां वचनं प्रीतिपूर्वकं तदानि बुद्धियोगं ब्रह्मेयमानुपयन्ति ते तेषामेवाङ्गनं पट्टं महामज्ञानचमतमः दशायमात्मभावस्तो व्यमधिपेन भाषतः अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परमं भवान् पुरुषं च सतं दिव्यम् आदिदेवम् अजं विभुम् अहोत्सवविषय सर्वे देवर्षि नारदस्तदा आशितो देवलो व्यास स्वयं चैव प्रविशिमे सर्वमेतत्कृतं मन्ये यन्मां वदसि केशव न हि ते भगवन् व्यक्तिं विदुर्देवानदानवः स्वयमेवात्मनात्मानं वेतत्वं पुरुषोत्तम भूता भवान् भूतेश देव देव च कल्पते भक्तुमारस्य शेषेण दिव्ययात्मविभूतया याभिर्विभूतिर्लोकनिमस्तं व्याप्रतिष्ठसि कथं विद्यमहं योगी स्तं सदा परिचिन्तयम् केषु केषु च भावेषु चिन्त्योऽसि भगवन् मया विशालेनात्मनो योगं विभूतिं च जनार्दन शिन्वतो नास्ति मे अमृतम् श्रीभगवानुवाच हन्ता ते कथयिष्यामि दिव्ययात्मा विभूतया प्रधन्यता कुरु श्रेष्ठा नस्यन्तो विस्तरेश सर्वभूताशय स्थिता अहमादिश्च मध्यं च भूतानाम् अन्तरे च आदित्यानामहं विष्णु ज्योतिषं द्रव्यं शुमम् मरुतमस्मि नक्षत्राणां शशि वेदानां सामवेदोऽस्मि देवानामस्मि वासव इन्द्रियाणां मनश्चास्मि भूतानामस्मि चेतना रुद्रानां शङ्करश्चास्मि वितेषु यक्षराक्षसं वासुदानामपकश्चास्मि व्यरुचिकारिणमहं पुरुषासं च मुख्यामं विधिपातां बृहस्पतिम् शेरणिनामहं स्कन्दा सरसमस्मि सागरः महर्षिणं विपुराहं गीरमस्मैकमक्षरम् यज्ञानरुचपयज्ञोऽस्मि स्थावरानिमालयः अश्वतः सर्ववृक्षाणां देवश्रियं च नारद गन्धर्वं सितारतः सिद्धानं कपिलो मुनि उच्चैषवसमश्वानं यदि मम मृतोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम् अयोध्यानामहं वज्रं धेनुमस्मि कामधु प्रजश्चस्मि गन्धर्वसर्पणमस्मि वासुकी अनन्तश्चस्मि नागानं वरुणो यातसमहं पीतेनामर्यमा चास्मि यामसंयमतामहं प्रह्लादश्चस्मि दैत्यानां कालकलयतामहम् मृगाणां च मृगेन्द्रमहं वैनद्येयश्च पक्षिणां पावनपावतमस्मि रामशस्त्रभृतमहं जानमकरश्चास्मि श्रुतस्समस्मि जानवी सर्गाणामलिरन्तश्च मध्यं चैवहमर्जुन अध्यात्मविद्यविज्ञानं वादाप्रवरतमहम् अक्षरमकरोऽस्मि द्वन्द्वासमसिनस्य च अहं मे वक्षय कालो दत्ताहं विश्वतो मुख मृत्यु सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्ति श्रीवाक्च नारीणं स्मृति मेधादिति क्षमा बृहत्सामर्थता साम्नं गायत्री छन्दसामहम्
मासामागशीशोऽमृतुनां कुसुमाकरः द्युतं चलयतामस्मि तेजस्तेजस्विनामहं जयोऽस्मि व्यवसायोऽस्मि सर्वं सर्ववतामहं विष्णुनं वासुदेवोऽस्मि पाण्डवानां धनञ्जय मुनिनां काविनं सनकविः दण्डोदामयतम् अस्मि नित्यरश्मि चिकीर्षिताम् मौनं चैवस्मि गूयानं ज्ञानं ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं ददामर्जुन न तत् अस्ति विना यस्यान्मया भूतं चराचरं नान्तोऽस्ति मम दिव्यानां विभूतिनं परं तव एष तु एषत प्रोक्तो विभूतिर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमरुचितमेव वा तदेव भगच्छत्वं मम तेजोऽंशसम्भवम् अथावपौमितेन कि ज्ञातेन तव अर्जुन विष्टाव्याहमिदं कृत्स्नमिकं शिनस्तुतो जगत् इति श्रीमहाभारते शतसहस्रं समयवैशक्यं विश्वभारतीयभागवतोपनिषत्सु ब्रह्मविद्यायोगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोग नाम दशमोऽध्यायः अतैकदशोऽध्यायः विश्वरूपदर्शनयोगः अर्जुन उवाच मदनुग्रहाय परमं गुह्यमध्यात्मसङ्गितं यद्वायोक्तं वचसेना मोहोऽयं विगतो मम भवाप्ययो हि भूतानां श्रुतो विस्तर्षो मया त्वत्ता कमलपत्राश्च महात्म्यमपि च व्ययम् एवमेतच्च तत्ता त्वम् आत्मनं परमेश्वर द्रष्टुमिच्छामि ते रूपम् ऐश्वर्यं पुरुषोत्तम मनस्य यदि तच्चार्यं मया द्रष्टुमिति प्रभो योगेश्वर ततो मे त्वं दर्शयात्मानमव्ययम् श्रीभगवानुवाच पश्यामि पात्ररूपाणि शतशतसहस्रशः नानाविधानि दिव्यानि नानाधनाकृतीनि च पश्यादित्यं वसुन्द्रुद्रं अश्विनौ मारुतस्तथा बहून्यदृष्टपूर्वाणि पश्यश्चर्याणि भारत यैकतरं जगत्कृत्स्नं पश्याद्यसाचराचरम् महादेहे कुदाकेश यश्चान्य द्रष्टुमिच्छसि न तु मां शक्यसे द्रष्टुम् अननेव चक्षुषा दिव्यां ददामि ते चक्षु पश्यामि योगमैश्वरम् सञ्जयोवाच एवम् उक्त्वा ततो राजन् महायोगेश्वरो हरि दर्शयामास पर्तया परमं रूपमैश्वरम् अनेकवक्त्रनयानम् अनेकद्भुतदर्शनम् अनेक दिव्यभारानं दिव्यानेकोत्तदायुधं दिव्यामयम्बराधारं दिव्याकन्दानुलेपनं सर्वश्चर्यामयं देवम् अनन्तं विश्वतोमुखं दिविसूर्यसहस्रस्य भवेद्युगवत्तिता यदिभासदृशीसस्य भासस्तस्य महात्मनः तत्रैकस्तं जगत्कृष्णं प्रविवक्तम् अनेकधा अपश्यादेवदेवस्य शरीरे पाण्डवस्तथा तथा सविस्मयाविष्टोरिष्टोमादनञ्जय प्रणम्य शिरसा देवं कृतं चलिर्भाषत अर्जुन उवाच पश्यामि देवं सर्वदेवदेः सर्वं सदा भूतविशेषसङ्गं प्रमाणमीशं कमलासनस्थं ऋषिंश्च सर्वं मुरगंश्च दिव्यम् अनेक बहुदरा वक्रनेत्रं पश्यामि तव सर्वतो अनन्तरूपं नान्तं न मध्यं न पुनश्च वादिं पश्यामि विश्वेश्वर विश्वरूपं किरीटिनं गदिनं चक्रिणं च तेजोरशिं सर्वतो दीप्तिमन्तं पश्यामि त्वां दुर्निक्षं समन्तारकाद्युतिमप्रमेयम् त्वामक्षरं पारमं वेदितव्यं त्वामस्य विश्वस्य परं निधानं त्वमव्ययशश्वत धर्मगोप्ता सनातनस्त्वं पुरुषो ममतो मे अनादिमध्यन्तमानन्दवीरम् अनन्तबाहुं शशिसूर्यनेत्रं पश्यामि त्वं दीप्तहुताशवक्त्रं स्वतेजसा विश्वमिदं तपन्तम्
द्यावा पृथिव्योरिदमन्तरमि व्याप्तं त्वयैकेन दिशश्चु सर्वः विश्वाद्भुतं रूपम् उग्रं तवेदं लोकत्रयं प्राव्यथितं महात्म्यम् आमीत्वा सुरसङ्गामिशन्ति केचित् पिता पञ्चदयो विमलन्ति स्वासित्युक्त्वा महर्षि सिद्धसङ्गा सुखं त्वमस्तु श्रीमि पुष्कलादि रुद्रादित्यावासवो ये च साध्या विश्वेऽस्मिनो मारुतश्चोष्मपश्चात् गन्धर्वयक्षासुरसिद्धसङ्गा वीक्षन्ति त्वां विस्मिताश्चैव सर्वे रूपं माते बहुवक्त्रनेत्रं महाबहो बहुबहुरूपारं बहुदरं बहुदं श्राकरालं दृष्ट्वा लोकप्राव्यथितास्तताहं नभास्पृशं दीप्तमनेकवर्णं व्यटाननं दीप्तविशालनेत्रं दृष्ट्वा हि त्वं प्राव्यथितान्तरात्मा दृप्तं न विन्दामि शमं च विष्णो दंष्ट्रासरलानि च ते मुखानि त्रिष्वेकगलानलसन्निपानि दिशो न जनेन लभे च शर्म प्रसीदेश जगन्निवास अमी च त्वं दर्शरसपुत्रा सर्वे सैवानि न पारसङ्गै भीष्मद्रोणसुतपुत्रसदर्शौ सहस्मदीयति योगमुखै वक्रानि चेत्वारमानाविशन्ति दंष्ट्रासरलानि भयानकानि केचित् लग्नादशनन्तरेषु सन्दिश्यते चोर्वितैरुत्तमाङ्गै यथा नरीनं बहवो अङ्गुवेगा समुद्रमेवाभिमुखा द्रवन्ति तथा तवामि नरलोकवीर विशन्ति वक्रं न विज्वलन्ति यथा प्रदीप्तं ज्वलनं पतङ्गा विशन्ति नशाय समृद्ध वेगा तथैव नशाय विशन्ति लोका सवाभिमक्रानि समृद्ध वेगा लीयसे ग्रासमनल्सोकान् समग्रं वरनै ज्वलति तेजोवीरपूर्वशनात्समग्रं पाशस्तभोग्राप्रतपङ्क्ति विष्णो अख्यायिमेको भवानुग्ररूपो नमोऽसु देव परप्रसीद विज्ञातमिच्छामि भवन्तमाद्यं न हि प्रजनामि तवा प्रसिद्धम् श्रीभगवानुवाच कालोऽस्मि लोकाक्षयकृत् प्रवृद्धो लोकान् समाहर्तुमिहा प्रवृत्ता ऋते विद्वना भविष्यन्ति सर्वे स्थिता प्रत्यनिकेषु योधा अस्मात्मुत्तिष्ठय शोलभस्व जित्वा शत्रुं भुङ्क्ष्वराज्यं समृद्धम् मयैव ते नियत पूर्वमेव निमित्तमात्रं भव सव्यसाचिन् द्रोणं च भीष्मं च जयाद्रतं च कर्णं तदान्यमपि योधवीर मया तं सञ्जयिमा व्यथिष्ट सञ्जय उवाच एतत् श्रुत्वा वाचनं केशवस्य कृतं जलिवेपमनागिरीति नमस्कृत भूयैव कृष्णं सगद्गदं भीतविलप्रणम्य अर्जुन उवाच स्थाने ऋषिकेश तवा प्रकीर्त्या जगत्प्रहृष्यत्तनुरज्यते च रक्षासि पितामि विश्वप्रभवन्ति सर्वेणाशन्ति च सिद्धसङ्गा कस्माच्चते नानमलन्महात्म्यं करिष्यसि ब्रह्मणोऽव्याधिकर्त्रे अनन्तदेवेश जगान्निवास त्वमक्षरश्च दश तत्परं यत् त्वमादिदेव पुरुष पुराणस्तमस्य विश्वस्य परं निदानं वेदस्य वेद्यं च परं धमः त्वया ततं विश्वमनन्तरूपा वायुर्यमोदेव वर्णाशङ्का प्रजापतिस्त्वं प्रपितामहश्च नमो नमस्ते सुशास्त्र कृत्वा पुनश्च भूयोऽपि नमो नमस्ते नमः पुरस्तादपृष्टतस्ते नमोऽस्तु ते सर्वत एव सर्वा अनन्तविरामितविक्रमस्त्वं सर्वं समप्नोषि ततोऽसि सर्वा सखेति मत्वा प्रसवं निरुक्तं हे कृष्ण हे यादव हे सखेति अजानतमहिमनं तवेदं मया प्रमादप्रमयेनवपि यश्चावासात्तमसत्कृतोऽसि विहारशयासनभोजनेषु
एकोत्तमप्यञ्चतत्समक्षम् तक्षामेकामहमप्रमेयम् पितासि लोकस्य चराचरस्य रमस्य पूजस्य गुरुर्गरीयम् न भक्षमस्याप्यधिका कुतुन्यो लोकत्रयेऽप्यप्रतिमा प्रभावा तस्मात् प्रणम्या प्रणिदायकायम् प्रसादयेवामामीशमित्यम् पितैव पुत्रस्य सखैव सख्यो प्रिया प्रियायासि देव सुतुम् अदृष्ट पूर्वम् निशितोऽस्मि दृष्ट्वा त्वयेन च प्राप्यति तम् मनो मे तदेव मे दर्शय देवरूपम् प्रसीदेश जगम् निवास कीर्तितम् करिणम् चक्रहस्तम् इच्छामि तम् द्रष्टुमहम् तदेव तेनैव रूपेण च दुर्भुजेन सहस्रबहो भवति श्रीभगवानुवाच मया प्रसन्नेन तवाचनेदम् रूपम् परम् दर्शितमात्मयोगा तेजोमयम् विश्वमनन्तमाद्यम् यन्मे त्वदन्येन न दृष्टपूर्वम् न वेदयज्ञाजननैर्न जनैर्न चाक्रियभिर्न तपोभिरुग्रै एवम् रूपशक्यहम् त्रिलोके दृष्टम् त्वदन्येन गुरु प्रवीर मते व्यतमा च विमूढभावो दृष्ट्वा रूपम् घोरमिदम् ममेदम् प्रीतमना पुनस्त्वम् तदेव मे रूपमिदम् प्रपश्य सञ्जय उवाच विजार्जुनम् वासुदेवस्तत्वा स्वकम् रूपम् दर्शयमास भूया स्वयम् नाश च भीतमेनम् भूत्वा पुनः सौम्यवपूर्वमात्मा अर्जुन उवाच दृष्ट्वैदम् मानुषम् रूपम् तपः सौम्यम् जनार्दन इदानीमस्मि संवृत्ता सचेता प्रकृतिम् गता श्रीभगवान् उवाच सुदुर्दर्शम् इदम् रूपम् दृष्टवानस्यम् मम देवाद्यस्य रूपस्य नित्यम् दर्शनकाङ्क्षिणा नाम वेदेन तपसा न दानेन न चिञ्चया शक्य एवम् विदो द्रष्टुम् दृष्टवानसि मम यथा भक्त्या त्वनन्यया शक्या एवमिवोऽर्जुन ज्ञातुम् द्रष्टुम् च तत्त्वेन प्रवेष्टुम् च परम् तप मत्कर्मनिर्मत्परमो मद्भक्तसङ्गमर्जित निर्वैर सर्वभूतेषु यस्मीति पाण्डव इति श्रीमहाभारते शतसहस्रेण संहितायां वैशिष्ट्यं भीष्मपर्वणि भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णार्जुनसंवादे विश्वरूपदर्शनयोग नमेतदशो अध्यायः अथ द्वादशो अध्यायः भक्तियोगः अर्जुन उवाच एवं सततयुक्ताये भक्तस्त्वां परिपाशते ये चाप्यक्षरमव्यक्तम् तेषाम् के योगवित्तमः श्रीभगवानुवाच मया वेश्यामनो ये माम् नित्ययुक्ता उपासते श्रदया परयोपेतस्य मे युक्ततमा मतः यदि अक्षरम् न निर्देश्यम् न व्यक्तम् परिपाशते सर्वत्र ब्रह्मचिन्त्यम् चाकृतः समाचलम् ध्रुवम् सामयमिन्द्रियाग्रामम् सर्वत्र सामबुद्धया ते प्राप्नुवन्ति मामेव सर्वभूतहिते रतः क्लेशोऽधिकतरस्तेषाम् न व्यक्तशक्तचेतसम् दुःखम् प्राप्यते ये तु सर्वाणि कर्माणि मयि सन्यस्य मत्परा अन्येनैव योगेन मध्यायन्त उपासते तेषामहं समुद्धाता मृत्युसंसारसागरात् भवामि न चिरात्पाता मया निशितचेतसाम् मयैव मनादत्वा मयि बुद्धिं निवेशय निवशिष्यसि मायैव अतर्ध्वं न संशय अतः चित्तं समाधातुं न शक्नोषि मयि स्थिरम् अभ्यासयोगेन ततो मायाशाकुं धनञ्जय अभ्यासेऽपि असमर्थोऽसि मत्कर्म परमो भव मदर्थमपि कर्माणि कुर्वन् स्थितिमवाक्ष्यसि ऐतदप्यशक्तोऽसि कर्तुं योगमश्रितः सर्वकर्मफलात्यागं तथा गुरु यदात्मवान् श्रेयो हि ज्ञानमभ्यस्य ज्ञानध्यानम् विशिष्यते ज्ञानात् कर्म फलत्यागस्य गच्छन्तीरनन्तरम्
अद्वेष्टा सर्वभूतानां मैत्रं करुणैव च निर्मामो निरहंकारा समदुःखसुखक्षमी संतुष्टा सततं योगी यतात्मदृढनिश्चया मयार्पितमनोबुद्धिर्मद्भक्तस्य मे प्रिया यस्मान्नोद्विजते लोको लोकान्नोद्विजते चया हर्षमर्षभयोद्वेगैर्मुक्तो यस्य मे प्रिया अनपेक्षा शुचिर्दक्षा उदासीनो कर्तव्यतः सर्वारम्भ परित्यागी यमद्भक्तस्य मे प्रिया यो न हरिष्यति न दृष्टि न शोचति न कंक्षति शुभाशुभ परित्यागी भक्तिमाम्यस्य मे प्रिया शत्रौ च मित्रे च दधामानापमानयोः शीतोष्णसुखदुःखेषु समासङ्गा विवर्जिता तुल्यनिन्दस्तुतिर्मौनि सन्तुष्टेन केनचित् अनेकेतस्थिरमतिर्भक्तिमाम्य प्रियो नरः ये तु धर्म्यमृतं नीतं यथोक्तं परिपास्यते शदानामत्परमा भक्तस्य अतीव मे प्रिया इति श्रीमहाभारते सप्तसहस्रयुग संहितायां वैशिष्ट्यं विष्णुपर्वणि श्रीमद्भगवद्गीतोपनिषत्सु ब्रह्मविद्याय योगशास्त्रे श्रीकृष्णसंवादे भक्तियोग नाम द्वादशोऽध्यायः त्रयोदशोऽध्यायः प्रकृतिपुरुषविवेकयोगः अर्जुन उवाच प्रकृतिं पुरुषं चैव क्षेत्रक्षेत्रज्ञमेव च एतद्वेदितुमिच्छामि ज्ञानं ज्ञेयं च केशव श्रीभगवानुवाच इदं शरीरं कौन्तेय क्षेत्रं विद्या विधीयते एतद्यो वेति तं प्राहु क्षेत्रज्ञ इति तद्विदः क्षेत्रज्ञं चापि मां विधि सर्वक्षेत्रेषु भारत क्षेत्रज्ञयो ज्ञानं यत्तज्ज्ञानं मतं मम तच्छेत्रं यश्च यादृक्ष यद्विकारी यतश्च यत् स चायो यत्प्रभावश्च तत्समासेन मे श्रीनु ऋषिभिर्बहुधा गीतं छन्दोभिर्विविधैः पृथक् ब्रह्मसूत्रपदैश्चैव हेतुमद्भिर्विनिश्चितैः महाभूतन्यहङ्कारो बुद्धिरव्यक्तमेव च इन्द्रियाणितशैकं च पञ्चचेन्द्रियगोचरः ईर्ष्या द्वेष सुखं दुःखं सङ्घातश्चेतनादृति एतच्छेत्रं समासेन सविकारम् उदारितम् अमानित्वं मदम्बित्वं महिंसक्षत्रिराजवम् इन्द्रियादेषु वैराग्यं नानाहङ्कार एव च जन्म मृत्युचराव्यादि दुःखदोषानुदर्शनम् अशक्त्यनन विश्वङ्गा पुत्रधारगृहादिषु नित्यं च समचित्तत्वं निशानिष्टोपपत्तिषु मयि चान्यन्ययोगेन भक्तिरव्याभिचारिणी विविक्तादेशसेवितं मरति जनसंशदि अध्यात्मज्ञाननित्यत्वं तत्त्वज्ञानार्थदर्शनम् एतज्ज्ञानमिति प्रोक्तं न ज्ञानं यद्धतोऽन्यथा ज्ञेयं यत्तत् प्रवक्ष्यामि यस्य त्वां वृत्तमश्नुते अनादिमत्परं ब्रह्म न सत्तं नासदुच्यते सर्वतपानि पारं तत् सर्वत्र शिशिरोमुखं सर्वत्र श्रुतिमल्लोके सर्वमावृत्य तिष्ठति सर्वेन्द्रियागुणाभाषं सर्वेन्द्रियाविवर्जितम् अशक्तं सर्वभृश्चैव विगुणं भूनपुक्ति च बहिरन्तश्च भूतानम् अचरं चरमेव च सूक्ष्मत्वादज्ञेयं दूरस्थं चान्तिके च तत् अविभक्तं च भूतेषु विभक्तमिव च स्थितं भूतभ्रातृ च तज्ज्ञेयं ग्रसिष्णु प्रभविष्णु च ज्योतिषामपि तज्ज्योतिस्तमस परमुच्यते ज्ञानं ज्ञेयं ज्ञानागम्यं हृदि सर्वस्य विस्तृतम् इति क्षेत्रान्तदा मद्भक्त एतद्विज्ञाय मद्भवयोपपद्यते प्रकृतिं पुरुषं चैव विज्ञानादिभावपि विकारश्च गुणंश्चैव विधि प्रकृतिसंभवान् कार्याकरणकर्तृत्वे हेतु प्रकृतिरुच्यते पुरुषसुखदुःखानां भोक्तृत्वे हेतुरुच्यते पुरुषप्रकृतिस्वहि भुङ्क्ते प्रकृतिजाङ्गुणम्
जन्मसु उपद्रष्टानुमन्तचाभातभोक्ता महेश्वर परमापेति चाभ्युक्तो देस्मिन् पुरुषवरः पुरुषं प्रकृतिमिन्द्रमनसर्वतवर्तमानं येन स भूयोऽपि जायते जयेनात्मानि पश्यन्ति केचित् आत्मानात्मनेन योगेन कर्मयोगेन जानन्ता शुक्रनिद्य उपासते तेऽपि च पितरन्त्येव मृत्युं सुतिपायनः यावत् सञ्जायते किञ्चित् सत्त्वं स्थावर जङ्गमं क्षिद्रक्षिद्रज्ञ संयोगात् तद्विधि परदर्शव समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरं विनश्यत् च विनश्यन्तं यपश्यति स पश्यति समं पश्यन्ति सर्वत्र समवस्थितमीश्वरं नहि नास्त्यात्मनात्मानं ततो याति परां गतिं प्रकृत्यैव च कर्माणि क्रियमाणानि सर्वशः यपश्यति तदात्मानम् अकर्तारं स पश्यति यदा भूतं पृथक् भावम् एकः समं पश्यति तदैव च विस्तारं ब्रह्म सम्पद्यते तदा अनादिकं निर्गुणात्वात् परमात्मयमव्ययः शरीरस्थोऽपि कौन्तेय न करोति न लिप्यते यतः सर्वगतं सौक्ष्म्यदाकाशं नोपलिप्यते सर्वभावस्थितो देहे तदात्मनोपलिप्यते यथा प्रकाशयत्यैककृष्णं लोकमिमं रविः क्षेत्रं क्षेत्रे तथा कृष्णं प्रकाशयति भारत क्षेत्रज्ञयोरेवं मन्तरं ज्ञानचक्षुषा भूता प्रकृतिमोक्षं च ये विद्युर्यान्ति ते परम् इति श्रीमहाभारते शतसहस्रयं संहितायां वैश्विक्यं भीष्मपर्वणि श्रीमद्भगवद्गीतसुपनिषत्सु ब्रह्मविद्यायोगशास्त्रश्रीकृष्णार्जुनसंवादे पुरुषविवेकयोगनामत्रयोदशोऽध्यायः।